द्राभे अंधसः द्राभे अंधसः द्राभे अंधसः अंधसस्पते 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 पथे दरिद्रत पथे दरिद्रत पथे दरिद्रत दरिद्रन्नीललोहित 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 नीललोहितेति नीललोहित नीललोहितेति नीललोहित नीललोहितेति नीललोहित येषां पुरुषाणां येषां पुरुषाणां येषां पुरुषाणां पुरुषाणामेषां पुरुषाणामेषां येषां पशूनां येषां पशूनां येषां पशूनां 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 भेर्मा रोमो मोहितिमो येषां किं किंचन च नाममत आममदित्या ममत याते ते रुद्र रुद्रशिवा शिवा तनोः शिवा विश्वाह भेषजी विश्वाह भेषजीति विश्वाह भेषजी विश्वाह भेषजीति विश्वाह भेषजी शिवा रुद्रस्य भेषजी भेषजीतया तयानः नो मृड मृडजीवसे जीवस इति जीवसे
इमागुं रुद्राय इमागुं रुद्राय इमागुं रुद्राय रुद्राय तवसे रुद्राय तवसे रुद्राय तवसे तवसे कपर्दिने तवसे कपर्दिने तवसे कपर्दिने कपर्दिने क्षयद्वीराय कपर्दिने क्षयद्वीराय कपर्दिने क्षयद्वीराय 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 क्षयद्वीरायेति क्षयत वीराय क्षयद्वीरायेति क्षयद् वीराय क्षयद्वीरायेति क्षयद् वीराय ती शॉर्ट क्षयद्वीरायेति क्षयत वीराय क्षयद्वीरायेति क्षयद् वीराय क्षयद्वीरायेति क्षयद् वीराय प्रभरामहे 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 परामहे मतिम् भरामहे मतिम् भरामहे मतिम् मतिमिति मतिम् मतिमिति मतिम् मतिमिति मतिम् यथा नः यथा नः यथा नः नश्यम् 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 शमसत शमसत् शमसत् असद्विपदे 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 द्विपदे चतुष्पदे द्विपदे चतुष्पदे द्विपदे चतुष्पदे द्विपद इति द्विपदे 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 चतुष्पदे विश्वम् चतुष्पदे विश्वम् चतुष्पदे विश्वम् चतुष्पद इति चतुः पदे चतुष्पद इति चतुःपदे चतुष्पद इति चतुःपदे विश्वं पुष्टं विश्वं पुष्टं विश्वं पुष्टं पुष्टं ग्रामे पुष्टं ग्रामे पुष्टं ग्रामे ग्रामे अस्मिन् ग्रामे अस्मिन् ग्रामे अस्मिन् अस्मिन्ननातुरम् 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 अनातुरमित्यनातुरम् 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 मृडानः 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 नो रुद्र नो रुद्र नो रुद्र रुद्रोत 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 उतनः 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 नोमयः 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 मयस्कृधि मयस्कृति मयस्कृति कृधि क्षयद्वीराय कृधिक्षयद्वीराय कृधिक्षयद्वीराय क्षयद्वीराय नमसा क्षयद्वीराय नमसा क्षयद्वीराय नमसा
नमसा क्षयद्वीरायेति क्षयत वीराय क्षयद्वीरायेति क्षयत् वीराय क्षयद्वीरायेति क्षयत् वीराय नमसा विधेम नमसा विधेम नमसा विधेम विधेमते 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 तयिति ते तैति ते तैति ते यश्चं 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 शं च शं च शं च क्षयोः क्षयो क्षयो योश्च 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 मनुः चमनुः चमनुः मनुरायजे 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 आयजे पिता आयजे पिता आयजे पिता आयजयित्य आयजे आयजयित्या यजे आयजयित्या यजे पिता तत् पिता तत् पिता तत् तदश्याम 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 अश्याम तव अश्याम तव अश्याम तव तव रुद्र तव रुद्र तव रुद्र रुद्रप्रणीतौ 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 प्रणीताविति प्रणीतौ प्रणीताविति प्रणीतौ प्रणीताविति प्रणीतौ मानः मान मान नो महान्तम् नो महान्तम् नो महान्तम् महान्तमुत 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 उत्तमा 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 मानः मान मान नो अर्भकम् नो अर्भकम् नो अर्भकम् अर्भकम् मा अर्भकम् मा अर्भकम् मा मानः मान मान न वुक्षन्तम् न उक्षन्तम् न उक्षन्तम् वुक्षन्तमुत उक्षन्तमुत उक्षन्तमुत उत्तमा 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 मानः मान मान वुक्षितम् न उक्षितम् न उक्षितम् उक्षितमित्युक्षितम् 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 मानः मान मान नोवदीः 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 वधीः पितरम् वधीः पितरम् वधीः पितरम् पितरम्मा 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 मोद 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 उत मातरम् उत मातरम् उत मातरम् मातरम् प्रियाः मातरम् प्रिया मातरम् प्रिया प्रियामा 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 मानः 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 नस्तनुवः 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 तनुवो रुद्र तनुवो रुद्र तनुवो रुद्र रुद्ररीरिषः रुद्ररीरिषः रुद्ररीरिषः
रीरिष इति रीरिषः रीरिष इति रीरिषः रीरिष इति रीरिषः मानः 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 न स्तोके न स्तोके न स्तोके लोके तनये तोके तनये तोके तनये तनये मां तनये मा तनये मा मानः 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 आयुषी न आयुषे न आयुषे आयुषि मां आयुषिमा आयुषिमा मानः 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 नो गोषु नो गोषो नो गोषो गोषुमा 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 मानः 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 नो अश्वेषु नो अश्वेषु नो अश्वेषु अश्वेषु रीरिषः अश्वेषु रीरिषः अश्वेषु रीरिषः रीरिष इति रीरिषः रीरिष इति रीरिषः रीरिष इति रीरिषः वीरान्मा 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 मानः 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 नो रुद्र नो रुद्र नो रुद्र रुद्रभामितः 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 भामितो वदीः भामितो वधीः भामितो वधीः वधीर्हविष्मन्तः वधीरविष्मन्तः वधीरविष्मन्तः विष्मन्तो नमसा अविष्मन्तो नमसा अविष्मन्तो नमसा नमसा विधेम नमसा विधेम नमसा विधेम विधेमते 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 दयिति ते तैति ते तैति ते आरात्ते आराते आराते ते गोग्ने ते गोग्ने ते गोग्ने गोग्नपूत गोग्न उत गोग्न उत गोग्न इति गोग्ने गोग्न इति गोग्निने गोग्न इति गोग्निने उत पूरुषग्ने उत पूरुषग्ने उत पूरुषग्ने पूरुषग्ने क्षयद्वीराय पूरुषग्ने क्षयद्वीराय पूरुषग्ने क्षयद्वीराय पूरुषग्न इति पूरुषग्ने पूरुषग्न इति पूरुषग्ने पूरुषग्न इति पूरुषग्ने क्षयद्वीराय सुम्नम् क्षयद्वीराय सुम्नम् क्षयद्वीराय सुम्नम् क्षयद्वीरायेति क्षयत् वीराय क्षयद्वीरायेति क्षयद् वीराय क्षयद्वीरायेति क्षयद् वीराय सुम्नमस्मि सुम्नमस्मे सुम्नमस्मे अस्मि ते अस्मे ते अस्मे ते अस्मि इत्यस्मि अस्मे इत्यस्मे अस्मे इत्यस्मे ते अस्तु ते अस्तु ते अस्तु
अस्वित्यस्तो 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 रक्षा च रक्षा च रक्षा च चनः चनः नो अधि नो अधि नो अधि अधि च अधि च अधि च देव चदेव चदेव देव ब्रूहि देव ब्रूहि देव ब्रूहि ब्रूह्यदा ब्रूयदा ब्रूयदा अधा च अधा च अधा च चनः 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 न शर्म न शर्म न शर्म शर्म यश्च शर्म यश्च शर्म यश्च यश्चिद्विबर्हाः यश्च द्विबर्हाः यश्च द्विबर्हाः विबर्हा इति द्विबर्हाः विबर्हा इति द्विबर्हाः विबर्हा इति द्विबर्हाः स्तुहि श्रुतं सुहिश्रुतं सुहिश्रुतं श्रुतं गर्तसदं श्रुतं गर्तसदं श्रुतं गर्तसदं गर्तसदं युवानं गर्तसदं युवानं गर्तसदं युवानं गर्तसदमिति गर्तसदं गर्तसदमिति गर्तसदं गर्तसदमिति गर्तसदं युवानं मृगं युवानं मृगं युवानं मृगं मृगं न मृगं न मृगं न भीमं न भीमं न भीमं भीममुपहत्नं भीममुपहत्नं भीममुपहत्नम् उपहत्नुमुग्रम् उपहत्नमुग्रम् उपहत्नमुग्रम् उग्रमित्युग्रम् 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 मृडाजरित्रे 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 रित्रे रुद्र जरित्रे रुद्र जरित्रे रुद्र रुद्रस्तवानः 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 स्तवानो अन्यं सवानो अन्यं सवानो अन्यम् अन्यं ते अन्यं ते अन्यं ते ते अस्मत् ते अस्मत् ते अस्मत् अस्मन्नि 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 निवपन्तु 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 वपन्तु सेनाः वपन्तु सेनाः वपन्तु सेनाः सेना इति सेनाः सेना इति सेनाः सेना इति सेनाः परिणः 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 नो रुद्रस्य नो रुद्रस्य नो रुद्रस्य इन्द्रस्य हेतिः रुद्रस्य हेतिः रुद्रस्य हेतिः हेतिर्वृणक्तो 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 नक्तु परि वृणक्तो वरि वृणक्तो वरि परित्वेषस्य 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 द्वेषस्य दुर्मतिः द्वेषस्य दुर्मतिः द्वेषस्य दुर्मतिः दुर्मतिरघायोः दुर्मतिरघायो दुर्मतिरघायो दुर्मतिरिति दुः मतिः दुर्मतिरिति तु
दुर्मतिरिति दुर्मतिः अगायोरित्यगा योः अगायोरित्यगा यो अगायोरित्यगा यो अवस्थिरा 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 स्थिरा मगवद्भ्यः स्थिरा मगवद्भ्यः स्थिरा मगवद्भ्यः मगवद्भ्यस्तनुष्व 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 मगवद्भ्य इति मगवत् भ्यः मगवद्भ्य इति मगवत् मगवत् मगवद्भ्य इति मगवत् भ्यः मगवद्भ्य इति मगवत् भ्यः मगवद्भ्य इति मगवत् भ्यः तनुष्वमीद्वः तनुष्वमीड्वः तनुष्वमीड्वः मीद्वस्तोकाय मेड्वस्तोकाय मेड्वस्तोकाय लोकाय तनयाय तोकाय तनयाय तोकाय तनयाय तनयाय मृडय तनयाय मृडय तनयाय मृडय मृडयेति मृडय मृडयेति मृडय मृडयेति मृडय मीडुष्टम शिवतम मीडष्टम शिवतम मीडष्टम शिवतम मीडुष्टमेति मीडुः तम मीडष्टमेति मीडो तम मीडष्टमेति मीडो तम शिवतम शिवः शिवतम शिवः शिवतम शिवः शिवतमेति शिव तम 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 Oh no, started anyway. शिवो नः शिवो नः शिवो नः न सुमनाः न सुमनाः न सुमनाः सुमना भव सुमना भव सुमना भव सुमना इति सुमनाः सुमना इति सुमनाः सुमना इति सुमनाः भवेति भव भवेति भव भवेति भव परमे वृक्षे परमे वृक्षे परमे वृक्षे वृक्ष आयुधम् वृक्ष आयुधम् वृक्ष आयुधम् आयुधम् निधाय आयुधम् निधाय आयुधम् निधाय निधाय कृत्यम् निधाय कृत्यम् निधाय कृत्यम् निधायेति निधाय निधायेति निधाय निधायेति निधाय कृत्यम् वसानः कृत्यम् वसानः कृत्यम् वसानः वसान आ वसान आ वसान आ आचर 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 चरपिनाकम् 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 पिनाकम् बिभ्रत पिनाकम् बिभ्रत पिनाकम् बिभ्रत बिभ्रदा बिभ्रता बिभ्रता आगहि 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 गहीति गही गहीति गहि गहीति गहि विकिरित विलोहित विकिरित विलोहित विकिरित विलोहित विकिरितेति
किरित विकिरिते दिवि किरित विकिरिते दिवि किरित विलोहित नमः विलोहित नमः विलोहित नमः विलोहिते दिवि लोहित विलोहिते दिवि लोहित विलोहिते दिवि लोहित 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 विलोहिते दिवि लोहित विलोहिते दिवि लोहित विलोहिते दिवि लोहित नमस्ते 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 ते अस्तु ते अस्तु ते अस्तु ते अस्तु अस्तु भगवः अस्तु भगवः अस्तु भगवः भगव इति भगवः भगव इति भगवः वः भगव इति भगवः भगव इति भगवः भगव इति भगवः यास्ते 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 ते सहस्रं ते सहस्रं ते सहस्रं सहस्रगं हेतयः सहस्रगं हेतयः सहस्रगं हेतयः हेतयोऽन्यं हेतयोऽन्यं हेतयोऽन्यम् अन्यमस्मत् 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 अस्मन्नि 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 निवपन्तु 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 पन्तु ताः वपन्तु ताः वपन्तु ताः ता इति ताः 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 सहस्राणि सहस्रधा सहस्राणि सहस्रधा सहस्राणि सहस्रधा सहस्रदा बाहुवोः सहस्रदा बाहुवो सहस्रदा बाहुवो सहस्रदेति सहस्रदा सहस्रदेति सहस्रदा सहस्रदेति सहस्रदा बाहुवोस्तव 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 तव हेतयः तव हेतयः तव हेतयः हेतय इति हेतयः हेतय इति हेतयः हेतय इति हेतयः तासामीशानः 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 ईशानो भगवः ईशानो भगवः ईशानो भगवः भगवः पराचीना भगवः पराचीना भगवः पराचीना भगव इति भगवः भगव इति भगवः भगव इति भगवः पराचीना मुखा पराचीना मुखा पराचीना मुखा मुखाकृतिं मुखाकृति मुखाकृति कृधीति कृधि कृधीति कृधि